हरि बोला, हरि हरि बोला, हरि हरि बोला। योगिनश्चैव पश्यन्तात्मानवस्थिता चक्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः। तदादित्वं गतं तेजो जगदभासयतेऽखिल यच्छन्द्रामसि यच्चाग्नो तत्तेजो विद्धि मामगौ। कामाविश्वच भूतानि धारयादहमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः। प्राणपानः समायुक्ता पचमन्यं चतुर्विध। सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च। वेदैश्च सरदैरहमेव विद्यो वेदान्तकृद्वेदविदेद चाह द्वावैमो पुरुषो।